కొంచెం కూర్చోండి. సంతోషం ఇదంతా వచ్చారే. ఇంకా నడకుండా కొంచెం కుదురుగా. All devotees, please repeat after me for Sankalpam. Do. Harihi Om Namah Sadase Namaha Shatasaspadaye Namasaginam Puroganam Chakshushe Namo Dive Namapradevyai Saprasa Sabam Me Gopaya Ye Satabhya Sabasataha Tan Indriyapadat Guru Sarvamayur Upasatam Sarvebhyah Sri Vaishnavebhyo Namaha Swaminaha Bhavat Padamole Maya Samarpitam Imam Saubharanim Dakshinam Kinjadapi Yatoktam Dakshinamiva Tambulancha Swigritya Asya Devadevasya Bhagavato Vasudevasya Akilandakoti Brahmanda Nayagasya Ananda Garuda Visvakshena Divya Parivara Parivardasya Sri Bhuminila Alavelumanga Padmavati Sameda Prasanna Venkateshwara Swami Sannidho Yadasakti Sri Satyanarayana Swami Vrata Pujam Kartum Yojyata Siddhim Anugrahanam. క్షేమం గురించి ప్రార్థన చేసుకోండి. వినా వెంకటేశం ననాదో ననాద సదా వెంకటేశం స్మరామి స్మరామి. హరే వెంకటేశ ప్రసీద ప్రసీద ప్రియం వెంకటేశ ప్రయచ్చ ప్రయచ్చ. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణే నమోస్తుతే. వక్రతుండ మహాకాయ సూర్యకోటిసమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. అలా కూర్చోండి అందరూ. అక్షంతలు ఎడం చేతులు పెట్టి కుడి చేతుల పైన పెట్టుకోండి. తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపదే తేయంగ్రియుగం స్మరామి. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతయే. యస్యత్ విరత భక్త్రార్ధ్యాః పారిషద్యాః పరస్సతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్షేణం తమాశ్రయే. హరిః ఓం తత్సత్. శ్రీ గోవింద గోవింద గోవిందః అస్య శ్రీ భగవదః మహాపురుషస్య విష్ణు ఆజ్ఞయా ప్రవర్తమానస్య ఆద్య బ్రహ్మణః ద్వితీయ పరార్తే శ్రీ వేదవరాహ కల్పే వైవస్వత మన్వంతరే అష్టావిగం శతధమే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే అమెరికాదేశే పశ్చిమే పార్శ్వే అస్మిన్ వర్తమానే వ్యవహారికः ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శ్రీ ప్లవనామ సంవత్సరే
उत्तरायणे शिशिरऋतौ माघमासे शुक्लपक्षे पौर्णम्यां शुभदितौ वासरः वासरस्तु भौमवासर युक्तायाम् आश्लेष नक्षत्र युक्तायां श्रीसुपनक्षत्र शुभयोग शुभकरण एवं गुण सकल विशेषेण विशिष्टायाम् अस्यां शुभदितौ मम గోత్ర నక్షత్రం పేరు చెప్పండి. दयानंद महर्षि गोत्रोद्भवस्य उत्तरफल्गुणे नक्षत्रे शल्वराज नामरेष्य शतभिषा नक्षत्रे सुगुणा नाम्याः आर्द्रा नक्षत्रे सोन्या नाम्याः सह कुटुम्बानां श्रीमानस्य कौण्डिन्य गोत्रोद्भवस्य वेंकटेश नामरेष्य अनुराधा नक्षत्रे मीरा नाम्याः अनुष नक्षत्रे भवानी नाम्याः आर्द्रा नक्षत्रे हेमनाथ नामरेष्य उत्तरभाद्रा नक्षत्रे गणेश नामरेष्य सह कुटुम्बानां काश्यप गोत्रोद्भवस्य कार्तिक नामरेष्य उत्तरभाद्रा नक्षत्रे राघव प्रताप नामरेष्य त्रिवण नक्षत्रे भार्गवी नाम्याः प्रकाश नामरेष्य मूला नक्षत्रे आराधना नाम्याः नक्षत्रे सौम्य लक्ष्मी नाम्याः उत्तरायण नक्षत्रे सह कुटुम्बानां काश्यप गोत्रोद्भवस्य सूर्यकुमार नामरेष्य भारती नाम्याः मेरी नाम्याः ज्योतिर्मयी नामरेष्य ऋणिजा नाम्याः सुमिता नाम्याः रीना नाम्याः सह कुटुम्बानां श्रीमानस्य गोत्रोद्भवस्य भारद्वाजस्य गोत्रोद्भवस्य शिवानी नाम्याः सुवर्ण नामरेष्य रंजीत नामरेष्य जयदीप नामरेष्य शीला नामरेष्य श्रीजा नाम्या कृष्ण नामरेष्य सह कुटुम्बानां भारद्वाज गोत्रोद्भवस्य इंडियन नामरेष्य झान नामरेष्य क्रिया नाम्याः कृष्णा नामरेष्य सुजाता नाम्याः येर नामरेष्य आशा नाम्याः खोर्न सह कुटुम्बानां श्रीमानस्य गोतराम गोत्रोद्भवस्य सुकन्या नाम्याः केशवमूर्ति नामरेष्य सुंदर धर्म नामरेष्य सत्यनारायण नामरेष्य सह कुटुम्बानां स्वाकुल गोत्रोद्भवस्य रामचंद्र नामरेष्य कल्याण नामरेष्य रविचंद्रन नामरेष्य अनुराधा नक्षत्रे विवेक साई नामरेष्य मृगशिरा नक्षत्रे किरण नामरेष्य लक्ष्मी नाम्याः विमला नामरेष्य सह कुटुम्बानां श्रीमानस्य कमंडल गोत्रोद्भवस्य राजगोपाल नामरेष्य श्यामला नाम्याः मृगशिरा नक्षत्रे श्रीकर नामरेष्य कौंडिन्य गोत्रोद्भवस्य दत्त नामरेष्य नीलम नामरेष्य प्रबल नामरेष्य प्रणोद नामरेष्य रोजिता नाम्याः कृष्ण नामरेष्य रेगन नामरेष्य सह कुटुम्बानां कौंडिन्य गोत्रोद्भवस्य गोपाल कृष्ण नामरेष्य नित्या नाम्याः दीपा नाम्याः डी नामरेष्य सह कुटुम्बानां कौंडिन्य गोत्रोद्भवस्य रेवती नक्षत्रे अरुण नामरेष्य चित्ता नक्षत्रे ब्रिंट नामरेष्य शुभ नक्षत्रे टैलर नामरेष्य शुभ नक्षत्रे जेनिफर नामरेष्य शुभ नक्षत्रे भारती नाम्याः अश्विनी नक्षत्रे प्रकाश नामरेष्य कौंडिन्य गोत्रोद्भवस्य गोपाल कृष्ण नामरेष्य कृतिका नक्षत्रे चंद्रिका नाम्याः शतभिषा नक्षत्रे केशव नामरेष्य विशाखा नक्षत्रे मीर नामरेष्य रोहिणी नक्षत्रे शिल्पा नाम्याः कृतिका नक्षत्रे कविता नाम्याः पूर्व नक्षत्रे सुदर्शन नामरेष्य ज्येष्ठा नक्षत्रे हरि नामरेष्य चित्ता नक्षत्रे कृष्णा नामरेष्य
सह कुटुम्बानां कौण्डिन्यगोत्रोद्घोषा मृगशिरा नक्षत्रे रामचन्द्रनामरेष्या आश्लेषा नक्षत्रे वनमालिनी नाम्या उत्तरा नक्षत्रे अनीशा नाम्याः शुभनक्षत्रे फ्रेंच नामरेष्या शरण्या नाम्याः आर्या नाम्याः मेघा नाम्याः अश्विनी नक्षत्रे शुभा नाम्याः अनुराधा नक्षत्रे सह कुटुम्बानां त्रयमादत्या नन्दिदुर्गोत्रोद्भवस्य मधुसूदन नामरेष्या अनुराधा नक्षत्रे अर्चित नारायण नामरेष्या विड नक्षत्रे सुदामिनी नाम्याः विड नक्षत्रे अनुर्महालक्ष्मी नाम्या अश्विनी नक्षत्रे सह कुटुम्बानां गोत्रोद्भवस्य नित्या नाम्या अनुराधा नक्षत्रे शोभा नाम्याः पूर्वभाद्रा नक्षत्रे निहाल नामरेष्या शीजल नामरेष्या नटाशा नाम्याः सह कुटुम्बानां शिवगोत्रोद्भवस्य पूर्वभाद्रा नक्षत्रे हरिहरन् नामरेष्या सदय नक्षत्रे लक्ष्मी नाम्या कृतिका नक्षत्रे मीनाक्षी नाम्याः सदय नक्षत्रे लक्ष्मी नाम्या त्रिकोण नक्षत्रे कार्तिक नामरेष्या रोहिणी नक्षत्रे इन्या नाम्याः हस्ता नक्षत्रे सह कुटुम्बानां त्रयमादत्या श्रीवत्सगोत्रोद्भवस्य श्रवण नक्षत्रे रमणी नाम्याः नक्षत्रे मदन नामरेष्या नक्षत्रे डन् नामरेष्या दिव्या नाम्याः धनिल नामरेष्या सह कुटुम्बानां श्रीवत्सगोत्रोद्भवस्य पूर्वाषाढा नक्षत्रे प्रसन्ना नामरेष्या सदभिषा नक्षत्रे उषा नाम्या श्लेषा नक्षत्रे सतीश नामरेष्या पूर्वाषाढा नक्षत्रे अंजय नामरेष्या श्रवण नक्षत्रे रवि चित्ता नक्षत्रे क्रिश्चन नामरेष्या यन ऋता नाम्याः सह कुटुम्बानां शुभगोत्रोद्भवस्य धनिष्ठा नक्षत्रे गणपति नामरेष्या मका नक्षत्रे गायत्री गुंटा नामरेष्या शतभिषा नक्षत्रे विनय नामरेष्या भारती नाम्या मूला नक्षत्रे शीला नाम्याः सह कुटुम्बानां तुळूर्वल्ली गोत्रोद्भवस्य अनुराधा नक्षत्रे नरेन्द्र नामरेष्या अनुराधा नक्षत्रे अनुराधा नाम्याः अनुराधा नक्षत्रे पुनर्वसु नक्षत्रे रुक्मिणी नाम्याः सदय नक्षत्रे कण्मणि नामरेष्या विष्णुगोत्रोद्भवस्य कल्याण नामरेष्या केट नक्षत्रे उषा महेश्वरी नामरेष्या केट नक्षत्रे विनोदिनी नाम्याः पूर्वाढ नक्षत्रे आदित्या नामरेष्या मंजुळा नाम्याः पूर्व नक्षत्रे सह कुटुम्बानां त्रयमादत्या गोत्रोद्भवस्य विष्णुगोत्रोद्भवस्य हिराशी नामरेष्या संजीव मूर्ति नामरेष्या विनता नाम्याः पुनर्वसु नक्षत्रे वेंकट शिवन नामरेष्या शिवानी नामरेष्या वेंकट मूर्ति नामरेष्या पुनर्वसु नक्षत्रे ललिता नाम्याः कस्तूरी नामरेष्या सह कुटुम्बानां त्रयमादत्या गोत्रोद्भवस्य नामरेष्या यजमानस्य अवर्गोत्रोद्भवस्य नवीन नामरेष्या नरे नामरेष्या नित्या नाम्याः अंजलि नामरेष्या सह कुटुम्बानां त्रयमादत्या गोत्रोद्भवस्य मयूरन्नामरेष्या मयूरनता नाम्याः मृगशिरा नक्षत्रे विजयलक्ष्मी नाम्या ज्येष्ठा नक्षत्रे अव्युक् नामरेष्या पुष्टमी नक्षत्रे उत्तरा नक्षत्रे सुब्रह्मण्यन नामरेष्या विड नक्षत्रे कनकविल नामरेष्या भारद्वाज गोत्रोद्भवस्य नरराज नामरेष्या कृतिका नक्षत्रे अनुसुया नाम्या मृगशिरा नक्षत्रे गणेश नामरेष्या मृगशिरा नक्षत्रे शीला मका नक्षत्रे अनुसुया अनुषम नक्षत्रे रवि नामरेष्या पद्मावती नाम्याः रोहिणी नक्षत्रे अजय नामरेष्या उत्तरा नक्षत्रे सह कुटुम्बानां
भारद्वाजगोत्रोद्भूष्यात्मैरानक्षत्रे श्रीहरिनाम्न्याः श्रवणनक्षत्रे रामलक्ष्मीनाम्न्याः भरणी नक्षत्रे श्रेयानाम्न्याः पूर्वाभाद्रानक्षत्रे शुकर्नाम्रेष्या भारद्वाजगोत्रोद्भूष्यानुराधानक्षत्रे श्रीनिवासनाम्रेष्या धनिष्ठानक्षत्रे वसन् नाम्रेष्या नित्यानाम्न्याः लीनानाम्न्याः भारद्वाजगोत्रोद्भूष्या श्रवणनक्षत्रे राजानाम्रेष्या कृतिकानक्षत्रे कृतिकारावनाम्रेष्या रोहिणी नक्षत्रे अनिष्टा नक्षत्रे स्वाति नक्षत्रे मनस्वितानाम्याः विष्णुगोत्रोद्भूषराजेश उत्तराभाद्रानक्षत्रे शिवगोत्रोद्भूष्या मृगशरानक्षत्रे धन दक्षिणामूर्तीनाम्रेष्यामि नीतानाम्याः ईशानानाम्याः ओमीशानाम्याः CEI कंपनी इति नामाङ्कितानां दिने दिने अभिवृद्ध्यर्थं हरितशगोत्रोद्भूष्या मृगशरानक्षत्रे प्रसादनाम्रेष्या विजयानाम्या अनुराधानक्षत्रे श्रीवत्सानाम्रेष्या मूलानक्षत्रे शारदाम्रेष्या श्रवणनक्षत्रे धनिष्ठानक्षत्रे नित्यानाम्याः निखोल्नाम्रेष्या अनुराधानक्षत्रे सह कुटुम्बानां हरितशगोत्रोद्भवस्य राम सुब्बारावनाम्रेष्या मखानक्षत्रे मालिनीनाम्याः विशाखानक्षत्रे अरन्नाम्रेष्या महतीनाम्या उत्तराषाढानक्षत्रे श्रीनाथनाम्रेष्या आदित्यानाम्रेष्या लतानाम्याः सह कुटुम्बानां हरितशगोत्रोद्भूष्य नंदो वेंकटनाम्रेष्या भरणी नक्षत्रे रतन्नाम्रेष्या धनिष्ठानक्षत्रे उषानाम्या अनुराधानक्षत्रे गुणनाम्रेष्या भरणी नक्षत्रे श्रीधरनाम्रेष्या धनिष्ठानक्षत्रे वेंकटनाम्रेष्या सह कुटुम्बानां कमलगोत्रोद्भूष्य वेंकटरेड्डीनाम्रेष्या रमणीरेड्डीनाम्रेष्या अनुराधानाम्याः उत्तेजरेड्डीनाम्रेष्या शुभानाम्याः स्वप्नकलानाम्याः विकासनाम्रेष्या विकासरेड्डीनाम्रेष्या रेखारेड्डीनाम्रेष्या तरुणीनाम्याः आर्द्रानक्षत्रे सह कुटुम्बानां त्रमानत्या खदैगोत्रोद्भूष्य नक्षत्रे नंदकुमार नाम्रेष्या मखानक्षत्रे रामस्वामी नाम्रेष्या पुराण नक्षत्रे शीला अम्माள் नाम्रेष्या विड नक्षत्रे उमादेवी नाम्याः सा कुटुम्बानां काश्यपगोत्रोद्भूष्य रघुनाथ नाम्रेष्या कृतिका नक्षत्रे हेमा ज्योति नाम्या पुष्यमे नक्षत्रे केशर नाम्रेष्या पवन नाम्रेष्या सौजन्या नाम्याः रीतिनाम्याः सा कुटुम्बानां काश्यपगोत्रोद्भूष्य ऋतुष्णाम्रेष्या चित्तनाम्रेष्या सुजातानाम्याः सोमनाथनाम्रेष्या विश्वनाथनाम्रेष्या प्रणवनाम्रेष्या सा कुटुम्बानां वेंकटरामकृष्णन्नाम्रेष्या पुष्यमे नक्षत्रे मूलानक्षत्रे विनयानाम्याः वेंकटकेशवनाम्रेष्या पूर्वाभाद्रानक्षत्रे शिल्पानाम्या मृगशरानक्षत्रे गोत्रं सह कुटुम्बानां त्रमानत्या कौण्डिन्यगोत्रोद्भवत्या ज्येष्ठानक्षत्रे रघुपतिनाम्याः उत्तरानक्षत्रे जानकीनाम्याः उत्तरानक्षत्रे मुत्तुलक्ष्मीनाम्याः हरिणीनाम्याः उत्तराषाढानक्षत्रे हरिणीनाम्याः पुनर्वसु नक्षत्रे कार्तिक नाम्रेष्या निकोल नाम्रेष्या मृगशिरानक्षत्रे सह कुटुम्बानां त्रमानत्या कौशिकगोत्रोद्भूष्य दिनकरनाम्रेष्या गायत्रीनाम्याः सुप्रियानाम्याः संजयनाम्रेष्या महर्षिनाम्रेष्या शीलानाम्याः नटराजनाम्रेष्या नारायणनाम्रेष्या कौशिकगोत्रोद्भूष्य उत्तरानक्षत्रे चंद्रशेखरनाम्रेष्या अनुराधानक्षत्रे उषाराणीनाम्याः विडनक्षत्रे नीरजानाम्याः अनुराधानक्षत्रे कामन्नाम्रेष्या कृतिकानक्षत्रे रामकुमारनाम्रेष्या श्रीवत्सगोत्रोद्भूष्य श्रीवत्सन्नाम्रेष्या पुनर्वसु नक्षत्रे सा कुटुम्बानां कौशिकगोत्रोद्भूष्य अनितानाम्याः काश्यपनाम्रेष्या
सहनानाम्यां ऋषरानक्षत्रे सा कुटुम्बानां गोत्रगोत्रोद्भूत्या गोत्रगोत्रोद्भूत्य विशाखानक्षत्रे रमेश नामरे उत्तराभाद्रा नक्षत्रे चंद्रनावरैत्य पुनर्वसु नक्षत्रे रमी नावरैत्य देवी नाम्या ज्येष्ठा नक्षत्र अनिता चंद्रनावरैत्य पूर्वाषाढ़ा नक्षत्रे अश्विनी चंद्रनावरैत्य सह कुटुंबानां कौंडिन्यसगोत्रोद्भवस्य लावण्यानाम्याः अनीशा नाम्या अनुराधा नक्षत्रे आर्या नाम्या रोहिणी नक्षत्रे मूला नक्षत्रे कृष्णा किशोर नावरैत्य कौंडिन्यसगोत्रोद्भवस्य पूर्वाषाढ़ा नक्षत्रे वंशी नाम्याः दृष्टा नक्षत्रे श्रीशा नाम्याः विशाखा नक्षत्रे रुहाणी सायनावरैत्य विशाखा नक्षत्रे ऋत्विक सायनावरैत्य सह कुटुम्बानां रमानस्य कौंडिन्यगोत्रोद्भवस्य मखा नक्षत्रे सत्यानाम्य धनिष्ठा नक्षत्रे सुशीला नाम्याः कश्यप गोत्रोद्भवस्य आर्द्रा नक्षत्रे सत्य वेंकट निखिल नावरैत्य ज्येष्ठा नक्षत्रे शारदा नाम्याः उत्तराषाढ़ा नक्षत्रे अपर्णा नाम्याः सा कुटुम्बानां मुद्गलोळ गोत्रोद्भवस्य नरहरि नामरैत्य अनुराधा नक्षत्रे भारती नाम्याः विशाखा नक्षत्रे सुधीर नावरैत्य पयल नावरैत्य जयमन नावरैत्य मालिनी नाम्याः वासवी श्रीनाम्याः आसना नाम्याः ईशान नावरैत्य सा कुटुम्बानां उलुट्ल गोत्रोद्भवस्य अर्जुन नावरैत्य वेंकट सुब्बाराव नावरैत्य कृष्ण चैतन्य नाम्याः ईशा नाम्या स्वाति नाम्या सा कुटुम्बानां पल्लेट्ल गोत्रोद्भवस्य अनुराधा नक्षत्रे विशाखं नावरैत्य अनुराधा नाम्याः विशाखा नक्षत्रे विजय मोहन नावरैत्य रेवती नक्षत्रे रंगानायकी नाम्याः पूर्व नक्षत्रे अरविंद नावरैत्य भरणी नक्षत्रे पशुपति गोत्रोद्भवस्य मूला नक्षत्रे अनिल कुमार नावरैत्य रोहिणी नक्षत्रे जवाहिनी नाम्याः पुष्टमयी नक्षत्रे हरिधर नावरैत्य पुष्यमी नक्षत्रे हरिषी नाम्याः सुधनोळ गोत्रोद्भवस्य हस्ता नक्षत्रे नामयस्य आत्मैषा नक्षत्रे रचना नाम्याः ज्येष्ठा नक्षत्रे उरी नावरैत्य अनुराधा नक्षत्रे निकल नावरैत्य सह कुटुम्बानां रमानस्य शाण्डिल्य गोत्रोद्भवस्य प्रदीप नावरैत्य अरुण नावरैत्य अनुपमा नाम्याः अनिल नावरैत्य आर नावरैत्य अनोद नावरैत्य ईशान नावरैत्य सह कुटुम्बानां कुंडल गोत्रोद्भवस्य रोहिणी नक्षत्रे मधुमिता नाम्याः उत्तराभाद्रा नक्षत्रे शरद नावरैत्य शिवगोत्रोद्भवस्य अत्रा नक्षत्रे वेंकट नावरैत्य त्रिभुवन नक्षत्रे सत्यानाम्याः रेवती नक्षत्रे अर्जुन नावरैत्य रेवती नक्षत्रे वसंता देवी नाम्याः अश्विनी नक्षत्रे प्रभावती नाम्याः श्रीवत्सगोत्रोद्भवस्य रंगा स्वामी नावरैत्य ज्येष्ठा नक्षत्रे सुधा नाम्या रोहिणी नक्षत्रे आनंद नावरैत्य आत्मैषा नक्षत्रे कृष्णा नावरैत्य अश्विनी नक्षत्रे दिव्या नाम्या धिका नक्षत्रे विक्रम नावरैत्य कृतिका नक्षत्रे सह कुटुम्बानां शुभगोत्रोद्भवस्य कार्तिक नावरैत्य शबरी नाम्याः चेत नक्षत्रे सुमित्रा नाम्याः सदय नक्षत्रे यशोदा नाम्याः चित्रा नक्षत्रे वेणुगोपाल नावरैत्य नक्षत्रे जयचंद्र नावरैत्य पुराण नक्षत्रे कल्याणी नाम्याः सह कुटुम्बानां शुभगोत्रोद्भवस्य सह कुटुम्बानां सुपर्णसगोत्रोद्भवस्य विवेक नावरैत्य स्वाति नक्षत्रे पवानी नाम्याः अनुराधा नक्षत्रे नीलकंठन नावरैत्य वृषरा नक्षत्रे कार्तिक नावरैत्य नावरैत्य नाग नटनामन नावरैत्य तारकायन गोत्रोद्भवस्य शुभमूर्ति नावरैत्य हस्ता नक्षत्रे
गिरिजानाम्याः अग्ने नक्षत्रे सत्यनारायण उत्तरायण नक्षत्रे प्रियानाम्याः पूर्वाषाढ नक्षत्रे रम्यानाम्याः श्रवण नक्षत्रे सह कुटुम्बानाम् वादलगोत्रोद्भोष्य मका नक्षत्रे आनन्द श्रीनिवासन्नाव्रैत्य विष्णुवे नक्षत्रे तलन्नाव्रैत्य अनुराधा नक्षत्रे मैत्रीणाम्या सह कुटुम्बानां विलचर्लगोत्रोद्भोष्य नरसारेड्डी नाम्रैत्य इंदिरा देवी नाम्याः मैत्री नाम्याः वेणुगोपाल रेड्डी नाम्रैत्य लक्ष्मी देवी नाम्रैत्य वृषा नक्षत्रे नाम्याः भारद्वाज गोत्रोद्भवस्य सह कुटुम्बानां विष्णुगोत्रोद्भवस्य आशा नाम्याः रोहन् नाम्रैत्य मोरिट् नाम्रैत्य सह कुटुम्बानां विष्णुगोत्रोद्भवस्य कृष्णप्पा नाम्रैश्च चित्ता नक्षत्रे आशा नाम्याः शारावणां नाम्रैत्याः हस्ता नक्षत्रे पुष्याना हर्षा नाम्या विष्णवे नक्षत्रे चित्रा नाम्याः मखा नक्षत्रे शैलराणी नाम्याः अत्लेषा नक्षत्रे मिलन् नाम्रैत्य सह कुटुम्बानां विष्णुगोत्रोद्भवत्य काशवगोत्रोद्भवत्य अनुराधा नक्षत्रे मुनियप्पा नाम्रैत्य उत्तरा नक्षत्रे शीला नाम्याः हस्ता नक्षत्रे ब्रह्म नाम्रैत्य स्वाति नक्षत्रे ईर् नाम्रैत्य अत्लेषा नक्षत्रे मनो नाम्रैत्य उत्तरा नक्षत्रे जीवन नाम्रैत्य सह कुटुम्बानां त्रिमानत्य गोत्रोद्भवत्य वाद्लगोत्रोद्भवत्य दृष्टा नक्षत्रे अपर्णा नाम्रैत्य हस्ता नक्षत्रे वेङ्कटा नाम्रैत्य शुभ नक्षत्रे शिवानी नाम्याः शुभ नक्षत्रे श्रीशाङ्ग नाम्रैत्य सह कुटुम्बानां मोनोलगोत्रोद्भवत्य अश्विनी नक्षत्रे प्रवीण नाम्रैत्य मखा नक्षत्रे माधवी नाम्याः पूर्वा भाद्रा नक्षत्रे नित्या नाम्याः अनुराधा नक्षत्रे नीरव नाम्रैत्य शुभगोत्रोद्भवस्य शुभ नक्षत्रे प्रसाद नाम्रैत्य दिव्या प्रकाश नाम्रैत्य आत्रेय प्रकाश नाम्रैत्य सह कुटुम्बानां आत्रेय गोत्रोद्भवत्य अनुराधा नक्षत्रे कमला राघवनाव्रैस्य सह कुटुम्बानाम् अश्रमानस्य गोत्रोद्भवस्य नाम्रैस्य यजमानस्य मनो महर्षि गोत्रोद्भवस्य शुभ नक्षत्रे संतोष नाम्रैत्य श्रीदेवी नाम्याः कौशिक गोत्रोद्भवस्य श्रवण नक्षत्रे शंकर कृष्णन् नाम्रैत्य अनुराधा नक्षत्रे सुशन कृष्णन् नाम्रैत्य शुभगोत्रोद्भवस्य शुभ नक्षत्रे भवानी नाम्रैत्य कशिपलोट नाम्रैत्य कौशिक गोत्रोद्भवस्य कृतिका नक्षत्रे अनिता कौशिक नाम्रैत्य शुभ नक्षत्रे विद्या कौशिक नाम्रैत्य सह कुटुम्बानां त्रिमानस्य शुभगोत्रोद्भवस्य अनिता नाम्याः विनील नाम्रैस्य सूर्या नाम्याः शुभगोत्रोद्भवस्य शुभ नक्षत्रे रीता नाम्रैत्य हेमंत नाम्रैत्य शौर्या नाम्याः आरुष नाम्रैस्य शुभगोत्रोद्भवस्य शुभ नक्षत्रे 16057 जोशी नाम्रैत्य आशा जोशी नाम्रैत्य अपर्णा जोशी नाम्रैत्य आत्मेश जोशी नाम्रैस्य वातलगोत्रोद्भवस्य पुष्यमे नक्षत्रे गणपति रामचंद्र नाम्रैत्य अनुराधा नक्षत्रे विद्या कृष्णमूर्ति नाम्रैत्य जमदग्निगोत्रोद्भवस्य विशाखा नक्षत्रे जयंत महेश नाम्रैत्य शुभ नक्षत्रे मृगशिरा नक्षत्रे विनोद महेशी नाम्याः शुभगोत्रोद्भवस्य आस्था नक्षत्रे कमला कृष्णा प्रिया नाम्याः अनुराधा नक्षत्रे अनुराग नाम्रैत्य मका नक्षत्रे अभिषेक नाम्रैत्य अत्रे गोत्रोद्भवस्य स्वाति नक्षत्रे वेंकट नाम्रैत्य पुष्यमे नक्षत्रे श्रीशल नाम्रैत्य पूर्वा फल्गुणी नक्षत्रे वेंकट नाम्रैत्य शतभिषा नक्षत्रे वेंकट नाम्रैत्य श्रीवत्स गोत्रोद्भवस्य ज्येष्ठा नक्षत्रे वेंकट सुब्रह्मण्यन नाम्रैत्य पूर्वाषाढ़ा नक्षत्रे स्वर्ण प्रिया वेंकट सुब्रह्मण्यन नाम्रैत्य स्वाति नक्षत्रे आकाश वेंकट नाम्रैत्य मृगशिरा नक्षत्रे आत्रेय वेंकट नाम्रैत्य
भारद्वाज गोत्रोद्भवस्य उत्तराषाढा नक्षत्रे वसुदेवीनि वसु वासुदेवनी नाम रीत्या पूर्वा बलगुणी नक्षत्रे श्रीप्रिया नाम रीत्या मूला नक्षत्रे श्रेयस नाम रीत्या पूर्वा भाद्रा नक्षत्रे समिता नाम्याः भूर्घोर गोत्रोद्भवस्य नक्षत्रे मनोज दंडिका नाम रीत्या भारद्वाज गोत्रोद्भवस्य पूर्व बलगुणी नक्षत्रे पूर्वा भाद्रा नक्षत्रे मैत्री नाम्याः मूला नक्षत्रे अहिनी नाम्याः पूर्व बलगुणी नक्षत्रे दिव्या नाम्याः मौद्गल्य गोत्रोद्भवस्य रेवती नक्षत्रे श्रीनिवासन दे साई नाम रीत्या उत्तरा बलगुणी नक्षत्रे सविता देसाई नाम रीत्या आस्था नक्षत्रे किशोर देसाई नाम रीत्या सह कुटुंबाना श्रीमानस्य उपमन्य मानविगोत्रोद्भवस्य द्रष्टा नक्षत्रे श्री अनिता नाम्याः कृतिका नक्षत्रे कल्पना श्रीनिवासन मूर्ति नाम रीत्या मृगशरा नक्षत्रे अपर्णा नाम रीत्या रेवती नक्षत्रे क्रिश्चियन नाम रीत्या कांडल्य गोत्रोद्भवस्य शुभ नक्षत्रे श्रीशा राव नाम रीत्या शान्वी नाम्याः सोम गोत्रोद्भवस्य भरणी नक्षत्रे साईराम वेल्ला नाम रीत्या अश्विनी नक्षत्रे श्रीमालिनी नाम्याः पुनर्वसु नक्षत्रे सिद्धार्थ नाम रीत्या धनिष्ठा नक्षत्रे श्रेया नाम रीत्या विश्वामित्र गोत्रोद्भवस्य कृतिका नक्षत्रे रामकुमार नाम रीत्या दृष्टा नक्षत्रे माधवी नाम्याः पूर्व बलगुणी नक्षत्रे प्रणव नाम रीत्या कोनोल्ड गोत्रोद्भवस्य शतभिषा नक्षत्रे रघुराम नाम रीत्या ज्येष्ठा नक्षत्रे यशोलता नाम्याः मृगशरा नक्षत्रे मनस्विनी नाम्याः पुनर्वसु नक्षत्रे सन्विता नाम्याः कौंडिन्यस्य गोत्रोद्भवस्य मूला नक्षत्रे कृष्णस्वामी नाम रीत्या पुष्यमे नक्षत्रे भवानीना नटराजन नाम रीत्या शुभ नक्षत्रे सबरीन नाम रीत्या शुभ नक्षत्रे मोनिका नाम्याः शुभगोत्रोद्भवस्य शुभ नक्षत्रे राजेश पाटिल नाम रीत्या बीला पाटिल नाम रीत्या कृतन पाटिल नाम रीत्या कृपा पाटिल नाम रीत्या प्रिया पाटिल नाम रीत्या नित्या पाटिल नाम रीत्या सह कुटुंबाना भारद्वाज गोत्रोद्भवस्य पूर्व बलगुणी नक्षत्रे वेंकट राजेश कुमार नाम रीत्या अनुराधा नक्षत्रे नागकीर्ति प्रकाश नाम रीत्या अनुराधा नक्षत्रे वेंकट नाग हरीश नाम रीत्या भारद्वाज गोत्रोद्भवस्य रोहिणी नक्षत्रे कबीर नाम रीत्या शुभ नक्षत्रे शौर्या नाम्याः प्रभु नाम रीत्या शुभगोत्रोद्भवस्य शुभ नक्षत्रे मीना नाम रीत्या ईश्वर नाम रीत्या कोमला नाम्याः राय नाम रीत्या शुभगोत्रोद्भवस्य श्रवण नक्षत्रे शैलजा प्रसाद नाम रीत्या ज्येष्ठा नक्षत्रे कृष्ण प्रसाद नाम रीत्या वृणी नक्षत्रे ఇది వేరే ఓకే ఉత్తరా నక్షత్రే కనక गौतमस्य गोत्रोद्भवस्य श्लेषा नक्षत्रे पद्मा वरनाशी नाम रीत्या उत्तराभाद्रा नक्षत्रे कनका नाम्याः चतुर्बल गोत्रोद्भवस्य अनुराधा नक्षत्रे प्रसाद नाम रीत्या उत्तरा बलगुणी नक्षत्रे प्रसाद रेड्डी नाम रीत्या विशाखा नक्षत्रे तरुण रेड्डी नाम रीत्या काश्यपस्य गोत्रोद्भवस्य पूर्व बलगुणी नक्षत्रे कार्तिकेयन नाम रीत्या शुभ नक्षत्रे कुंभर नाम रीत्या शुभ नक्षत्रे सुनीता नाम्याः ओमाल गोत्रोद्भवस्य पूर्व भाद्रा नक्षत्रे राजेश्वर नाम रीत्या श्रवण नक्षत्रे सुमन रेखा नाम्याः रोहिणी नक्षत्रे अनीका नाम्याः विशाखा नक्षत्रे आश्रित नाम रीत्या शुभ नक्षत्रे ईर्ना गुरु नाम रीत्या शुभ नक्षत्रे भारती नाम्याः शुभ नक्षत्रे अरुण नाम रीत्या सह कुटुंबानां सर्वेषां भक्तमहाजनानां क्षेमास्तैर्य धैर्यपरिवीर्याजरारोग्य
ऐश्वर्याभिवृद्ध्यर्थं लक्ष्मी सत्यनारायण स्वामी पूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं पूर्णमात्यांगा लक्ष्मी सत्यनारायण स्वामी व्रताचरण पूजाञ्च करिष्ये। अस्मिन् मण्डले अतिदेवता प्रत्यतिदेवता सहिताय बृहस्पतिग्रहम् आगश्च बृहस्पतिग्रहं कनकवर्णं कनकगन्धं कनकपुष्पं कनकमाल्यां भरधरं कनकच्छत्र ध्वजरथ पदाकादि शोभितम् अस्मिन् ग्रहमण्डले सूर्यग्रहस्य उत्तरदिग्भागे चनकदान्योपरि भगवन्तं बृहस्पतिग्रहम् आगश्च आवाहयामि स्थापयामि पूजयामि। शुक्रग्रहाय नमः। ओम प्रवच्छुक्राय भानवे परद्वहं हव्यं मतिञ्जाग्नये सुपोतम् यो देव्यानि मानुषा जनोगं श्री अन्तर्विश्वानि विद्मनाजिगाते इन्द्राणी मासुनार्दपत्नी मखमत्रवं नह्यस्यापरञ्जनजरधामरदेपतिः इन्द्रं वो विश्वदर्परि अवामहे जनेभ्यः अस्माकमस्तु केवलः। अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहिताय शुक्रग्रहम् आगश्च शुक्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्यां भरधरं श्वेतच्छत्र ध्वजरथ पताकादि शोभितम् अस्मिन् ग्रहमण्डले सूर्यग्रहस्य पूर्वदिग्भागे राजमाश धान्योपरि भगवन्तं शुक्रग्रहम् आगश्च आवाहयामि स्थापयामि पूजयामि। शनैश्वरग्रहाय नमः। ओम सन्नो देवीरपट्टयापो भवन्तु वेदये संयोर्विस्रवन्तु नः प्रजापतेन त्वदेतारण्यो विश्वाजातानि परितापपूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्याम पदयोरयेन। अस्मिन् मण्डले अतिदेवता प्रत्यतिदेवता सहिताय शनैश्वरग्रहम् आगश्च शनैश्वरग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्यं भरधरं नीलच्छत्र ध्वजरथ पताकादि शोभितम् अस्मिन् ग्रहमण्डले सूर्यग्रहस्य पश्चिमदिग्भागे तिलधान्योपरि भगवन्तं शनैश्वरग्रहम् आगश्च आवाहयामि स्थापयामि पूजयामि। राहुग्रहाय नमः। ओम कयानचित्राभुवदोदी सदा व्रतस्काः कयाधिष्टया व्रता आयङ्गौ प्रस्मिरक्रमेदतरन्मातरं पुनः पितरञ्च प्रियं सुवः। अस्मिन् मण्डले अतिदेवता प्रत्यतिदेवता सहिताय राहुग्रहम् आगश्च राहुग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्यां भरधरं नीलच्छत्र ध्वजरथ पताकादि शोभितम् अस्मिन् ग्रहमण्डले सूर्यग्रहस्य निरुदिग्भागे माषधान्योपरि भगवन्तं राहुग्रहम् आगश्च आवाहयामि स्थापयामि पूजयामि। केतुग्रहाय नमः। ओम केतुं गृह्णन्न केतवेपेशो मर्यापेशसे समुषिद्भिरजायताः ब्रह्मादेवानां पदविकवीनां ऋषिप्राणां गिषो मृगाणां योनो गृत्रानागस्वति तिर्वनानागस्सोमपवित्रमध्ये तिरेपन् सचित्रचित्रं चितयन्तमस्मै चित्रक्षत्रं चित्रतमं वजोतां चन्द्ररजं पुरवीरं मृगन्तं चन्द्रचन्द्रावगृणदे युवस्व। अस्मिन् मण्डले अतिदेवता प्रत्यतिदेवता सहिताय केतुग्रहम् आगश्च केतुग्रहं चित्रवर्णं चित्रगन्धं चित्रपुष्पं चित्रमाल्यं भरधरं चित्रच्छत्र ध्वजरथ पताकादि शोभितम् अस्मिन् ग्रहमण्डले सूर्यग्रहस्य वायवदिग्भागे कुलुत्तधान्योपरि भगवन्तं
केतुग्रहम् आगश्च आगश्च आवाहयामि स्थापयामि पूजयामि आदित्यादि नवग्रह देवताभ्यो नमः आसनं समर्पयामि नवग्रह देवताभ्यो नमः अर्घ्यं पाद्यम् आचमनीयं समर्पयामि नवग्रह देवताभ्यो नमः परिमलधूपमाग्रापयामि ओम जिदन्ते दक्षिणदोर्गः इंद्राजया जनपराजराजस्तुराजराजेति पूर्वत्यदोरदूर्वन्दं दूरयञ्जोत्मान् दूरयं वयन्दूर्वामः धूपमाग्रापयामि दीपं दर्शयामि नवग्रहदेवताभ्यो नमः कदलीफलानि निवेदयामि ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् देवसवितः प्रसादस्मिन्नत्वेन परिषञ्जामि अमृतोपत्रणमते ओम प्राणाय स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा परिमात्मने स्वाहा नवग्रहदेवताभ्यो नमः कदलीफलानि निवेदयामि निवेदनानन्तराचमनीयं समर्पयामि मंत्रपुष्पं समर्पयामि कर्पूरमङ्गलनीराजनं दर्शयामि ओम आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघवे केतवे नमः आदित्यादि नवग्रहदेवताभ्यो नमः कर्पूरमङ्गलनीराजनं दर्शयामि निराञ्जनानन्दमाचमनीयं समर्पयामि सर्वेषां भक्तानाम् आदित्यादि नवग्रहदेवता कृपाकटाक्षफलसिद्धिरस्तु नवग्रहदोषपरिहारोऽस्तु नवग्रहदेवताभ्यो नमः स्थापयामि पूजयामि इंद्रादि अष्टदिग्बालदेवताभ्यो नमः इंद्राय नमः अग्नये नमः यमाय नमः निरुते नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः मध्ये श्री रमासमेत श्री सत्यनारायण स्वामी परब्रह्मणे नमः गन्धपुष्पधूपदीपनिवेदनादि राजोपचारान् समर्पयामि इंद्रादि अष्टदिग्बालदेवताभ्यो नमः कदलीफलानि निवेदयामि निवेदनानन्तराजनमर्पयामि स्थापयामि पूजयामि इंद्रं वो विश्वदत्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः इंद्रादि अष्टदिग्बालदेवताभ्यो नमः कर्पूरमङ्गलनीराजनं दर्शयामि स्थापयामि पूजयामि सत्यनारायण स्वामिने नमः स्नानासनं समर्पयामि दन्तधावनं समर्पयामि जिह्वान्लेपनं समर्पयामि कण्डोषं समर्पयामि हस्तप्रक्षालनं समर्पयामि हस्तमुख द्वादशादि समर्पयामि हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् सभोगं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनादिरोगति एतावानत्यमहिमा अधोऽध्यायागुच्य पुरुषः पादोऽथ विश्वाभूतानि कृपादस्यामृतं दिवि कृपादोर्दोदये पुरुषः पादोऽस्येषावभात् पुनः ततो विश्वं जक्रामत् साधनानधने अपि तस्माद् विराटजायत विराजो अतिपूरुषः न जातोऽत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वत वसन्तो अस्यासीदाज्यम्
भीष्मयुष्मत्सरत्नभिः सप्तास्यासुन्दरिदयः त्रिशतमिदकृताः देवाय यज्ञं धन्वानाः अवर्तन् पुरुषं पदम् अन्यज्ञं वर्गिषित्रोक्तम् पुरुषं जातमकृतः येन देवाय दन्दा आत्यार्षयश्चये तस्मादित्या सर्वभूतः अमृतं मृषदाज्यम् वसूगुस्तागश्चक्रे वायव्याने आरण्यान् ग्राम्याचये तस्माद्यज्ञात् सर्वहृदः अमृतं मृषदाज्यम् वसूगुस्तागश्चक्रे वायव्याने आरण्यान् ग्राम्याचये तस्माद्यज्ञात् सर्वहृदः शुचः सामानि जज्ञरे छन्दागुं सयज्ञरे तस्मात् यजस्तस्मादजायत तस्मादस्मादजायन्त एकेजोपजाततः गावो गजज्ञरे तस्माज्जादाजावयः यत्पुरुषं यदतुः कथिधा व्यकल्पयन् मुखं किमत्यगो बाहु गावो रूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् भागोराजन्यकृतः पूरो ददस्य यद्वैस्यः अत्यागुं गोत्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् श्रीविष्णोऽद्यौ समवर्तत अद्यां भूमिर्दितस्रोत्रात् तदा लोकागं कल्पयन् वेदागमेदं पुरुषं महान्तम् आदित्यवर्णं तमरस्तु पारे सर्वाणि रूपाणि विचित्यतीरः नामानि वृत्तादिवदं विदास्ते माता पुरस्तात्यमुदा जकार चक्रप्रविद्वान् प्रतिदशतस्रः तमेवं विद्वानमृतैकभवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यातन् ते गणागं महिमानः सजन्ते यत्र पूर्वे दाद्यात् सन्ति देवाः अभ्यस्सम्भूतपृथिव्यैरथाश्च विश्वकर्मणः समवर्तताति तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदागमेदं पुरुषं महान्तम् आदित्यवर्णं तमतः परस्तात् तमेवं विद्वानमृतैक भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बकुता विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मजे ऋचं ब्राह्म्यं जनयन्तः देवाग्रे तदब्रुवन् यस्यैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे प्रीच्यते लक्ष्मीत्यपत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यार्तम् इष्टं मनीषाणाम् अमं मनीषाणाम् सर्वं मनीषाणाम्
ॐ तच्चं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् सन्नो अस्तु द्विपते सञ्चतुष्पते ॐ शान्ति शान्ति शान्तिः सत्यनारायण स्वामिने नमः स्नानानन्तरम् अलङ्कारासनं समर्पयामि देवसूक्त समायुक्ते यज्ञसाम समन्विते स्वरवर्ण प्रतिदेव वाससि प्रतिगृह्यतां वस्त्रार्थम् उपवीतार्थम् आभरणार्थं यज्ञोपवीतार्थं समर्पयामि दिव्यपरिमल गन्धं समर्पयामि हरिद्राचूर्णं कुङ्कुमाचूर्णं समर्पयामि पुष्पाणि पूजयामि नारायणाय नमः पादौ पूजयामि शेषसायिने नमः पुल्को पूजयामि कालस्वरूपिणे नमः लिङ्गे पूजयामि कमलनाभाय नमः नाभिं पूजयामि लक्ष्मी विलद्वक्षसे नमः वक्षस्थलं पूजयामि सङ्गरादि हस्ताय नमः हस्तान् पूजयामि चतुर्भागवे नमः भागं पूजयामि श्रीकण्ठाय नमः कण्ठं पूजयामि चन्द्रमुखाय नमः मुखं पूजयामि सत्यवाचे नमः वक्त्रं पूजयामि रवीन्द्रलोचनाय नमः नासिकां पूजयामि सर्वव्यापिने नमः शिरसा पूजयामि श्री सत्यनारायण स्वामी प्रीत्यर्थम् अष्टोत्तर शतनामावली पूजां करिष्ये ॐ श्रीकेशवाय नमः नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सत्यदेवाय नमः सत्यात्मने नमः सत्यबोधाय नमः सत्यपुरुषाय नमः सत्यनादाय नमः सत्यसाक्षिणे नमः सत्ययोगाय नमः सत्यज्ञानाय नमः सत्यज्ञानप्रियाय नमः सत्यनिधये नमः सत्यसम्भवाय नमः सत्यप्रभवे नमः सत्येश्वराय नमः सत्यकामिने नमः सत्यपवित्राय नमः सत्यमङ्गलाय नमः सत्यकल्पाय नमः सत्यप्रजापतये नमः सत्यविक्रमाय नमः सत्यसिद्धाय नमः सत्याच्युताय नमः सत्यभोगाय नमः सत्यधर्माय नमः सत्याग्रजाय नमः सत्यसन्तुष्टाय नमः सत्यवरागाय नमः सत्यपरायणाय नमः सत्यपूर्णाय नमः सत्यौषधाय नमः सत्यशाश्वताय नमः सत्यप्रवर्तनाय नमः सत्यविभवे नमः सत्यज्येष्ठाय नमः सत्यश्रेष्ठाय नमः सत्यविक्रमिणे नमः सत्यधन्विने नमः सत्यमेधाय नमः सत्यधीराय नमः सत्यकृतवे नमः सत्यकलाय नमः सत्यवत्सलाय नमः सत्यवासवे नमः
सत्यमोहाय नमः सत्यरुद्राय नमः सत्यब्रह्मणे नमः सत्यामृताय नमः सत्यवेदांगाय नमः सत्यसतुरात्मने नमः सत्यभोक्त्रे नमः सत्यशुचाय नमः सत्यार्चिताय नमः सत्येन्द्राय नमः सत्यसंगाय नमः सत्यस्वर्गाय नमः सत्यनियमाय नमः सत्यवेदाय नमः सत्यवेद्याय नमः सत्यपीयूषाय नमः सत्यमायाय नमः सत्यमोहाय नमः सत्यसुरानन्दाय नमः सत्यसागराय नमः सत्यतपसे नमः सत्यसिंहाय नमः सत्यमृगाय नमः सत्यलोकपालकाय नमः सत्यस्थिराय नमः सत्यौषधाय नमः सत्यशाश्वताय नमः सत्यदिग्बालकाय नमः सत्यधनुर्धराय नमः सत्यभुजाय नमः सत्यवाक्याय नमः सत्यगुरवे नमः सत्यज्ञायाय नमः सत्यसाक्षिणे नमः सत्यसम्प्रदाय नमः सत्यसंवर्धनाय नमः सत्यवर्णये नमः सत्यवायवे नमः सत्यशिक्षराय नमः सत्यानन्दाय नमः सत्यनिरजाय नमः सत्यश्रीपादाय नमः सत्यगुह्याय नमः सत्योदराय नमः सत्यहृदयाय नमः सत्यकलाय नमः सत्यनालाय नमः सत्यहस्ताय नमः सत्यबाघवे नमः सत्यजुह्वाय नमः सत्यमुख्याय नमः सत्यदंष्ट्राय नमः सत्यनासिकाय नमः सत्यस्तोत्रे नमः सत्यचक्षुषे नमः सत्यशिरसे नमः सत्यमकुटाय नमः सत्याम्बराय नमः सत्याभरणाय नमः सत्याच्युताय नमः सत्यश्रीवल्लभाय नमः सत्यगुप्ताय नमः सत्यधृताय नमः सत्यभामारदाय नमः सत्यग्रहरूपिणे नमः श्री सत्यनारायण स्वामी परब्रह्मणे नमः अष्टोत्तरशतनामि शतनामावली पूजां समर्पयामि समस्त परिवाराय सर्वदिव्यमङ्गलविग्रहाय श्री सत्यनारायण स्वामिने नमः परिमलधूपमाग्रापयामि ओं दूर्वस्य दूरदूरं धन्दूर्षञ्जोत्मान् दूर्यं वयं दूर्वामहामुद्दे प्रजातवेदोपग्नं निरृतिं मम पशुगस्य मह्यमावहं जीवनं जदिशो ददा दूर्वस्य दूरदूर्वन्दं दूरयञ्जोत्मान् दूर्यं वयं दूर्वामः बुद्धे प्रजातवेदोपग्नं निरृतिं मम पशुगस्य मह्यमावह जीवनं जदिशो ददा प्रत्यक्षदीपं दर्शयामि राज्यं त्रिवर्ति संयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश मम सौख्यं विवर्तय सत्यनारायणस्वामिने नमः प्रत्यक्षदीपं दर्शयामि महानैवेद्यं निवेदयामि भगवान् पुण्डरीकाक्षा सच्चिदानन्दलक्षणबलवीर्यमये भोगे नित्यतृप्ता तुमया तथा सात्मगताभिराधन भगवन्तं तर्पयिष्यामि सम्पूर्णं तत्र कल्पितम् అది బట్టలు పెట్టి అక్కడ బట్టలు పెట్టారు కదా అక్కడ బట్టలు పెట్టారు भगवान् पुण्डरीकाक्षा सिद्धान्तलक्षण बलवीर्यमये भोगैः नित्यतृप्ता तुमया तथा सात्मगतं मगधाभिराधन भगवन्तं तर्पयिष्यामि सम्पूर्णं तत्र कल्पितम् अनुग्रहार्थं भक्तानां भोक्तुम् आदादे प्रभोः पूज्यासनमर्पयामि पूज्यासनमर्पयामि भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् देवसविधप्रसवास्यन्नत्तेन पुरुषञ्जामि मूर्धो भद्रनमसि क्षीराप्रसादमानवेद्यनिवेदयामि दानाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणिमात्मवृतत्वाय मध्ये मध्ये पानं समर्पयामि पानीयं समर्पयामि पूजनानन्तरं नानाविधफलं निवेदयामि भूर्भुवस्सुवः
मूकीफलसमायुक्तं नागवल्लिफलैर्धं कर्पूर्णचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलार्थम् अक्षतां समर्पयामि नृत्यं प्रदर्शयामि गीतं द्रावयामि तामरं वीजयामि छत्रं समर्पयामि तामरं वीजयामि आन्दोलिकां समर्पयामि श्री सत्यनारायणस्वामिने नमः समस्तराजोपचारपूजां समर्पयामि कर्पूरमङ्गल नीराजनं दर्शयामि तद्विष्णोः परमं पदकं तदा पश्यन्ति सूर्यः दिवीव चक्षुराददं तद्विप्रातो विमन्यवो जागृपाकं सत्समिन्दते विष्णोर्यत्परमं पदं श्रीसत्यनारायणस्वामिने नमः कर्पूरमङ्गलनीराजनं दर्शयामि नीराजनानन्दमाचमनीयं समर्पयामि सर्वेषां भक्तानां श्रीसत्यनारायणस्वामि कृपाकटाक्ष फलसिद्धिरस्तु यमनियन्मया भक्तियुक्तेन पत्रं पुष्पं फलं जलं निवेदनञ्च नैवेद्यं तद्गृहाण अनुगम्यया मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनः यत्पूजितं मया देव परिपूर्णं तदस्तु ते अमोघं पुण्डरीकाक्षं नरसिंहं दैत्यदूतनं ऋषिकेशं जगन्नाथं वागीतं वरदायकं गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनातीतं जानकी वल्लभं हरिं प्रणमामि सदा भक्त्या नारायण मजपरं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते निस्तारस्य सर्वेषु सदा निष्ठ भयेषु च नामान्तेतानि संकीर्त्य ईप्सितं फलमाप्नुयात् सत्यनारायणं देवं वन्देहं कामदं प्रभुं लीलया विदधं विश्वं येन तस्मै नमो नमः सत्यनारायणस्वामिने नमः प्रदक्षिण साष्टांग नमस्कारान् समर्पयामि यानि कानि च पापानि जन्म जन्मान्तर कृतानि च तानि तानि विनश्यन्ति प्रदक्षिण पते पते पापोऽहं पापकर्माहं पापात्मा भाग्यसम्भवः त्राहि मां कृपया देव शरणागत वत्सल अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन सत्यनारायण स्वामिने नमः प्रदक्षिण साष्टांग नमस्कारान् समर्पयामि सर्वेषां मम सह कुटुम्बानां क्षेमस्थैर्य वीर्यविजय अभयारोग्य ऐश्वर्य अभिवृद्धि सिद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु लोकाः समस्ताः सुखिनो भवन्तु Shaunaka and 88,000 other rishis assembled at the forest of Naimisharanya and asked Maharshi Suta, the narrator of the Purana, O Maharshi, please tell us how mankind can attain salvation. Maharshi Suta answered, even Narada Muni had asked Lord Vishnu, the consort of Lakshmi, the same question. Let me repeat what Lord Vishnu told Narada. Please listen carefully. Narada, during one of his regular journeys to various worlds, came to the earth. There he saw people suffering as a result of their past deeds. To remove their suffering and offer salvation,
Narada traveled to Vishnuloka and found Lord Vishnu adorned with conch, chakra, gada, and lotus in his 4 hands, and a garland around his neck. Narada spoke humbly, O Supreme Lord, the Savior of the destitute and the troubled, I surrender at thy feet. Lord Vishnu greeted Narada and asked, Tell me what you want, and I will fulfill your wishes. Narada replied, O Bhagavan, people on earth are suffering in many ways as a result of their past sinful deeds. Please bestow thy grace and reveal to me as to how they can be helped. Lord Vishnu replied, Mankind can rid itself of all its sorrows by performing a puja called Satyanarayana Puja. This puja, when performed according to religious rites, will bring happiness, peace of mind, and wealth in this life and salvation beyond. On hearing this, Narada was filled with joy and addressed Lord Vishnu, O Lord, in your infinite grace, please tell me the details of the puja that you have just mentioned, how and when to perform it, and who has performed it before. Lord Vishnu answered, This puja can be performed on a full moon day. One must invite his friends and relatives and perform the puja with devotion, offering fruits, ghee, milk, curd, butter, wheat flour, sugar, and honey to God. After the puja is completed, he must read the story of Lord Satyanarayana and then distribute prasadam to everyone. The puja thus performed will bring fulfillment of one's wishes, particularly in Kali Yuga. This puja can bring contentment. Chapter 2. Maharshi Suta continued addressing the assembled rishis. O rishis, I will now tell you who have all observed the Satyanarayana Vrata in the past. Once there lived a very poor Brahmin in the beautiful city of Kasi. Plagued by acute hunger, he used to wander about in search of food. Lord Vishnu took the form of an old man, appeared before the poor Brahmin, and asked, Friend, why are you wandering aimlessly? The Brahmin replied, Sir, I am a very poor man, unable to bear the pangs of hunger. I beg for alms. Sir, if you know a way out of this misery, please tell me. Lord Vishnu, who was in the guise of an old man, replied, O Brahmin, Lord Satyanarayana grants the wishes of all his devotees and removes their sorrows. So you should perform his puja and reap its benefits. Lord Vishnu then explained the details of the Satyanarayana Vrata to the Brahmin and disappeared. The poor Brahmin resolved to perform the puja. After a sleepless night, he got up early in the morning and went to beg for alms. His mind fixed on only one thing, namely the puja. That day he got a lot of money with which he bought fruits, milk, curd, and honey and performed the puja with his friends and relatives. With Lord Satyanarayana's grace, he shed his poverty and lived a contented life. Every month on the full moon day, he performed the puja and finally attained moksha. Maharshi Suta continued, One day when this Brahmin from Kasi was observing Satyanarayana Vrata, a woodcutter entered his house and asked for water. Seeing the Brahmin performing the puja, the woodcutter inquired about the puja. The Brahmin, who had been bestowed with Lord Vishnu's grace, spoke, This is called Satyanarayana Vrata. One who observes the Vrata will be blessed by the Lord. I myself have been bestowed with wealth. The woodcutter was delighted to hear this. He learned the proper way to perform the puja, ate the prasad that was offered, and went his way. With Lord Satyanarayana in his mind, the woodcutter resolved that he would observe the Vrata with whatever he was going to earn by selling firewood that day. He went on that part of the city where rich people lived, sold the firewood, and made twice the normal profit. Pleased with his luck, the woodcutter bought bananas, sugar, ghee, milk, curd, honey, and wheat flour and performed the Satyanarayana Vrata Puja with his friends and relatives. By Lord Satyanarayana's grace, he too acquired enough wealth, lived comfortably,
and finally attained moksha. Chapter 3. Maharshi Suta continued, O best of ascetics, I will now tell you the story further. In the olden days, there lived a wise king by the name of Ulkamukha. He had mastered all his senses and always spoke the truth. He used to go to the temple every day and offer gifts to the Brahmins. His lotus-faced wife was a pure and pious woman. One day, the royal couple was performing Satyanarayana Puja at the banks of the river Bhadrashila. At that time, a merchant called Sadhu sailed by. Seeing the king perform some puja, Sadhu stopped his boat, got off, and addressed the king humbly. O king, would you kindly tell me what you are doing with such devotion and concentration? The king replied, O Sadhu, I have no children. In order that I may be blessed with children, I am worshipping the Lord Almighty Satyanarayana. On hearing this, Sadhu spoke humbly, O king, please tell me how to perform the puja. I would like to observe the vrata as I too have no children. The king told him all the details. Sadhu returned home and with great joy told his wife that they should perform Satyanarayana Puja, which will fulfill their desire to have children. He then resolved to perform the puja after the child was born. By the divine grace, Sadhu's wife Leelavati soon conceived and in due course gave birth to a beautiful girl who was named Kalavati. One day, Leelavati reminded her husband of his promise to perform Satyanarayana Puja. Sadhu told his wife that he would do the puja at the time of his daughter's wedding and got busy with his work. In the meantime, Kalavati grew up and blossomed into a lovely girl. Sadhu sent out messengers to find a suitable bridegroom for his daughter. One of the messengers found a good-natured and handsome boy in a Vaishya family from Kanchannagar. Sadhu found the boy to be a suitable match for his daughter and celebrated her marriage with great pomp and show. But Sadhu completely forgot about the Satyanarayana Puja, and then Lord placed a curse on Sadhu. Then, one day Sadhu went on a business trip with his son-in-law. He stopped to trade in Ratnapur, which was ruled by the king Chandraketu. During the time he was in Ratnapur, some thieves robbed the king's treasury and were running away. The king's soldiers followed them in hot pursuit. The frightened thieves threw all the things they had robbed near Sadhu and his son-in-law and then escaped. Finding the things of king's treasures near Sadhu and his son-in-law, the king's soldiers thought they were the thieves, arrested them and brought them before the king. The king ordered them to be chained and thrown into prison. Because of Lord's Maya, nobody even listened to what Sadhu had to say in his defense. King Chandraketu also confiscated all their merchandise. Lord Satyanarayana's curse did not spare even Sadhu's wife. Some robbers broke into her house and Leelavati lost everything. One day Kalavati was very hungry and went out of the house. She wandered here and there, stopped at a house where Satyanarayana Puja was being performed. She stayed at that place until the puja was finished and ate the prasad that was offered. When she reached home, it was very late in the night. Leelavati asked her where she had been. Kalavati told her mother that she was listening to Satyanarayana Katha in somebody's house. Leelavati at once remembered her husband's promise to perform the puja and resolved to observe the Satyanarayana Vrata herself. She collected all her relatives and friends and prayed to Lord Satyanarayana to forgive their sins. Lord Satyanarayana was pleased with Leelavati's prayers. He appeared before King Chandraketu in his dreams and told him to release the two merchants from prison as they were not the real thieves. If the king failed to do so, Lord Satyanarayana warned that his kingdom, wealth, and children would all disappear. Next morning, king told his counselors about his dream and ordered Sadhu and his son-in-law to be released and brought before him. The latter were frightened and stood before the king with bowed heads.
The king talked to them gently and said, "You too have suffered greatly because of your fate, but now there is nothing to fear." The king returned their merchandise, gave them new clothes and gifts, and bade them goodbye. Chapter 4. Sadhu and his son in law loaded their boat with the riches given to them by the king and sailed homewards. Lord Satyanarayana wanted to test Sadhu further. He took the form of an ascetic with a trident, appeared before Sadhu, and asked him what he was carrying in his boat. Without realizing that the ascetic was indeed Lord Satyanarayana in disguise, Sadhu laughed mockingly and said, "You Brahmin, were you thinking of stealing my things? We do not have any valuables in the boat except leaves and creeper plants." Whereupon Lord Satyanarayana replied, "O Sadhu, so be it." The god then departed in great haste and stood by the seashore. When Sadhu went into his boat, he discovered to his horror that the boat was filled with leaves and creeper plants, just as he had falsely told the ascetic. Sadhu swooned at the sight, but was revived by his son-in-law, who spoke, "This must be the curse of the ascetic. He must be a mystic. Let us go to him and ask for his forgiveness." The two merchants went to the seashore where the ascetic was meditating. They fell at his feet and repeatedly begged for his forgiveness. Pleased by Sadhu's devotion, the Lord said, "Sadhu, do not weep. You suffer because you have broken your promise time and time again." On hearing this, Sadhu prayed to God, "O Lord, even Brahma and other devas, drowned in your Maya, cannot comprehend your various forms completely. How can I, with my limited ability, comprehend your various forms? I pray according to my limited knowledge. Please show me your true form and bless me." Upon hearing this, God was pleased and granted his wishes by restoring his merchandise in the boat and disappeared. The two merchants then joyfully sailed homewards. On reaching their hometown, they sent a messenger to their wives to inform them of their safe arrival. At that time, Leelavati and Kalavati were performing Satyanarayana Puja. Leelavati quickly finished the puja and asked her daughter to do so. She then hurried to the seashore to meet her husband. Kalavati, in her eagerness to meet her husband, forgot to eat the prasad and rushed to the seashore. This action of hers angered Lord Satyanarayana. He caused the boat and her husband to drown in the sea. Not finding her husband, Kalavati started weeping. All were wonderstruck and frightened. Sadhu was at a loss to know what to do. Thinking that it was Lord Satyanarayana's Maya, he announced to everybody that he would perform Satyanarayana Puja and prayed to Lord Satyanarayana again and again. At this, Lord Satyanarayana, the savior of the sinners, was very pleased and said, "O Sadhu, your daughter did not eat the prasad in her haste to see her husband, and so I made him and the boat disappear. Let her go home and take the prasad and return." On hearing this, Kalavati rushed home and ate the prasad. When she returned to the seashore, she found to her joy her husband and the boat. Then Sadhu returned home happily with his relatives, performed Satyanarayana Puja on every full moon day. With God's grace, he enjoyed all the comforts in this world and finally attained salvation. Chapter 5. Maharshi Suta continued. Once there was a king called Tungadhwaja who underwent a lot of misery because he refused the Satyanarayana Prasad. One day after hunting, he was resting under a tree. Cowherds were happily performing Satyanarayana Puja nearby. The king, in vanity, refused the prasad they offered. When he reached his palace, he found that his kingdom, all his sons, his wealth, and everything had disappeared. Then it occurred to him that Lord Satyanarayana was probably angry with him. He went back to the cowherds, prostrated himself before Lord Satyanarayana, and performed the puja with great devotion. The Lord showered blessings, and the king regained everything he had lost earlier. He lived happily and reached Vaikuntha after his death. Maharshi Suta said,
O holy men, I have narrated to you the Satyanarayana Katha, which was originally told by Lord Vishnu to Narada Muni. By observing this vrata, mankind can attain salvation. In this Kali Yuga, observance of this vrata can lead to gratification of one's wishes. Thus ended the narration of Maharshi Sutta, after which Shaunaka and other rishis returned to their respective places. श्री भगवदाज्ञया भगवद्गैङ्करी रूपं श्री सत्यनारायण स्वामी प्रीत्यर्थं यथाशक्ति पुनर्पूजां करिष्ये। पुनर्पूजार्थं एते गन्धाक्षत पत्रपुष्प धूपदीप निवेदनादि समस्त राजोपचार पूजां समर्पयामि। सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भवम् विश्वं नारायणं देवमक्षरं परमं प्रभम् विश्वतः परमान् नित्यं विश्वं नारायणगं गतिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्याग्नेश्वरगं शाश्वतगं शिवमच्युतं नारायणम् आज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ज्योतिरात्मा नारायणपरः यच्चगं दृश्यते सर्वं दृश्यते यदेपि वा अन्तर्बहिश्चतः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेन्द्रं विश्वसम्भवम् पद्मघोषप्रतीकातकृतो मुखम् अतो निश्यामि तस्याप्यामुपरितिष्ठति हृदयं तद्विचार्य विश्वस्यायतनं महत् सन्दतकं शिरापि स्थूलं भत्यागासन्निपम् तस्यान्ते जुटिरकं सोऽस्मिन् तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये मकानग्निर्विश्वास्तिर्विश्वतो मुखः शोग्रपत्रिपदं दृष्टन्नाहाजनमरकविः सन्दापयति त्वं देवमाहातलभगस्तकः तस्य मध्ये पण्डितिका नियोर्द्रा व्यवस्थिता निलजोयतमध्यस्था विद्युल्लेख अपास्वरा निवारसोरवर्तन्वीतापास्या तनोपमा तस्यात्रिकाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा तदिवत्सकरित्सेन्द्र सोऽक्षरः परमस्वराट् पृथगं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदम्यरूपाक्षं विश्वरूपाय वै नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नारायणाय विद्महे तन्नो विष्णुः प्रचोदयात्। श्री सत्यनारायण स्वामिने नमः। अर्घ्यं पाद्यम् आचमनीयं समर्पयामि। कदलीफलानि निवेदयामि। बहुत्ववत्वादं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। देवसविदप्रद्वादस्यन्नत्तेन पुरुषञ्जामि सुगन्धास्तेन पुरुषञ्जामि। सत्यनारायणस्वामी महापुं कदलीफलं निवेदयामि। कदलीफलानि निवेदयामि। दानाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा दानाय स्वाहा समानाय स्वाहा ब्रह्मणे श्रीनिवासस्वाहा निवेदनार्थं राजमणिं समर्पयामि। मन्त्रपुष्पं समर्पयामि। स्वर्णपुष्पं समर्पयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् वधुमान् भवति। चन्द्रमापां पुष्पं पुष्पवान् प्रजावान् वधुमान् भवति। ययेवं वेद लोपमायतनं वेद आयतनवान् भवति। राजाधिराजाय प्रसज्यताजिने नमो वयं वै श्रवणाय कुर्महे। कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। हिरण्यपात्रं मदो पूर्णं ददाति द्रव्योदानेति एकदा ब्रह्मण उपकरति। एकदैव यजमानाय तेजो ददाति। तद्विष्णोः परमं पदकं ददाति।
चन्दी सूर्यः देव चक्षुराददम् अस्ति प्रादाविमन्यवोज कृपागं दत्तमिन्दते विष्णोर्यस्परमं पदम् पर्याप्यानन्दराय पर्वतोमोदिरात्रवुत्तममगर्भवति सत्याप्ते सर्वस्य सिद्धे सर्वमेव तेनाप्नोति सर्वं जयति यकान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् य आदनपरैराचार्यपुरोगमैः सर्वैश्चापूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् सत्यनारायण स्वामिनः कर्पूरमङ्गलनीराजनं नीराजनानन्दनमाचमनीयं समर्पयामि। सर्वेषां भक्तानां श्री सत्यनारायण स्वामी कृपा कटाक्ष फल सिद्धिरस्तु। చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం ఉదాసనాత్ యత్యతంతు మయా దేవ పరిపూర్ణం తదస్తుతే కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతేః स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्री कृष्णार्पणमस्तु। सत्यनारायण स्वामिने नमः। प्रदक्षिण साष्टांग नमस्कारान् समर्पयामि। यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। गम्बापकर्मा गम्बापात्मा भागिरम्भव रागिमां कृपया देवा तरणागतवत्सलाम् अन्यदा तरणं नास्ति त्वमेव तरणं मम तस्मात् कारुण्यभावेन रक्षो जनार्दन। सत्यनारायण स्वामिने नमः। प्रदक्षिण साष्टांग नमस्कारान् समर्पयामि। सर्वेषां मम सह कुटुम्बानां क्षेम धैर्य वीर्य विजय अभय आरोग्य ऐश्वर्य अभिवृद्धि सिद्धिरस्तु। इष्टकाम्यार्थ फल सिद्धिरस्तु। सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः